श्री गुरुभ्यो नमः शिव वेंकटेश विजय स्तोत्र दैवत दैवत मङ्गले मङ्गले पावन पावन कारण कारण वेंकट भूधर मौली विभूषण माधव भूधव देव जय भव माधव भूधव देव जय भव वाारिदसंनिमदेह दयाकरशारदनीरजचारुविलोचन देवशिरोमणिपादसरोरुम वेङ्कटशैलपते विजयीभर अञ्जनशैलनिवासनिरञ्जनरञ्जित मामभिषं च कृपामृतशीतलशीकरवर्षिदृशा जगदीश्वर भीतसमाधिकसारगुणाकर केवलसत्पतनो पुरुषोत्तम भीमभवार्णवतारणकोविदवेङ्कटशैलपतेर्विजयी भव स्वामी सरोवरतीरमाकृतकेलिमहारस लालसमानसारतबोधनचित्तनिकेतन शैलपते विजयी भव आयुधभूषणकोटिनिवेषितशङ्करताङ्गजितामतसम्मत शैलपते विजयी भव पङ्कजनानिलयाकृतिसौरभवासितशैलवनोपवनान्तर मन्द्रमहास्वनमङ्गलनिर्झर वेङ्कटशैलपते विजयी भव नन्दकुमारकगोकुलपालकगोपवधूवर कृष्णपरात् पर श्रीवसुदेवजन्मभयापः वेङ्कटशैलपते विजयी भव शैशवपातितपातकिपूतन धेनुके का शृङ्खासुरसूदन कालीयमर्दनकंसीरासक कृष्ण कृष्णजयी भव पालितसङ्गरभागवत प्रियसारथिताहिततोषपृथासुत पाण्डवदूतपराकृतभूभर काहि परावरनाथपरायण शातमखासुविभञ्जनपाटव सत्रिशिरखर दूषण दूषण श्रीरघुनायक रामरमासख विश्वजनीन हरे विजयै भव राक्षससोदरभीतिनिवारक धारण केसरी पुंगव देव देवजै भव कानन सिंह कुञ्जरसिंहमृगादिषु वत्सल श्रीवरसूरिनिरस्तभवाधर वेङ्कटशैलपते विजयी भव वादिसद्वसकृत्सूरिकथितं स्तवलं महत्कृषशैलपते श्रेयस्कामो नित्यं पटे सुदी श्रेयस्कामो नित्यं पटे सुदी इति श्रीवेङ्कटेशविजयस्तोत्रं सम्पूर्णम्